हिरण्यवर्णां हरिणीं स्वर्णरजस्रजां चन्द्रां हृणयमयी लक्ष्मीं जातवेदो मया वः। श्रीं नमः ह्रीं नमः क्रीं नमः श्रींगस्तु। ताम् आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यं हिरण्यं विन्देयं कामश्वं पुरुषानहम्। श्रीं नमः ह्रीं नमः क्रीं नमः श्रींगस्तु। अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहव्ये श्रीरामं देवी जुषदाम्। श्रीं नमः ह्रीं नमः क्रीं नमः श्रींगस्तु। कां संस्मितां हिरण्यप्रकारमार्दां ज्वलन्तीं तृप्तां ताप्रयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहव्ये श्रियम्। श्रीं नमः ह्रीं नमः क्रीं नमः श्रींगस्तु। चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोक्य देवी जुष्टामुदारां तामं पद्मनेमीं शरणं प्रपद्ये अलक्ष्मीर्मिनश्य त्वां वृणे। श्रीं नमः ह्रीं नमः क्रीं नमः श्रींगस्तु। आदित्यवर्णे तपसोऽधिजातो वनस्पतस्य वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु यायन्त्राश्च बाह्य अलक्ष्मीः। श्रीं नमः ह्रीं नमः क्रीं नमः श्रींगस्तु। उपेतु मां देवसखा कीर्तिश्च मरणासः प्रादुर्भूतोऽस्मि राष्ट्रस्मिन् कीर्तिमृद्धिं ददातु मे। श्रीं नमः ह्रीं नमः क्रीं नमः श्रींगस्तु। क्षुत्पिपासाम्लां ज्येष्ठाम् अलक्ष्मीं नाशाम्यहम् अभूतं समृद्धि च सर्वां निर्णोद्मे गृहात्। श्रीं नमः ह्रीं नमः क्रीं नमः श्रींगस्तु। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपहव्ये श्रियम्। श्रीं नमः ह्रीं नमः क्रीं नमः श्रींगस्तु। मनसः काममः कोतिं वाचः सत्यमशिमहि पशूनामरूपमन्नस्य मयि श्रेः श्रियतामं यशः। श्रीं नमः ह्रीं नमः क्रीं नमः श्रींगस्तु। कर्दमेन प्रजाभूता मयि सम्भवकृतं श्रंवासे मे कुले मातरं पद्ममालिनीं। श्रीं नमः ह्रीं नमः क्रीं नमः श्रींगस्तु। आपः सृजन्तो स्निग्धानि चिक्लित्वा स्मागृहे नीचे देवी मातरं श्रंवासे मे कुले। श्रीं नमः ह्रीं नमः क्रीं नमः श्रींगस्तु। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हृणयमयी लक्ष्मीं जातवेदो मया वः। श्रीं नमः ह्रीं नमः क्रीं नमः श्रींगस्तु। आर्द्रां या कर्णीं यष्टिं स्वर्णां हेममालिनीं सूर्यां हृणयमयी लक्ष्मीं जातवेदो मया वः। श्रीं नमः ह्रीं नमः क्रीं नमः श्रींगस्तु। अमम्मावह जातवेदो लक्ष्मीमन्पद्मनीं यस्यां हृदयं प्रभुतं गावो दासो अश्वानि विन्देयं पुरुषानहम्। श्रीं नमः ह्रीं नमः
क्रीं नमः श्रेयंस्तु। यः शुचिः प्रियतो भूत्वा जुहूयादाज्यमन्वहम् श्रियः पञ्चदर्शञ्चः श्रीकामः सततं जपेत्। श्रीं नमः ह्रीं नमः क्रीं नमः श्रेयंस्तु।